ನಮಸ್ಕಾರ ಸ್ನೇಹಿತರೆ, ಶುಭೋದಯ ಎಲ್ರಿಗೂ. ಶುಭ ಗುರುವಾರ ಸ್ನೇಹಿತರೆ. ಈ ದಿನ ಎಷ್ಟು ವಿಶೇಷ ಅಂತ ಹೇಳಿದ್ರೆ ನಿಮಗೆ ತಿಳಿಸ್ತಾ ಹೋಗ್ತೀನಿ. ಈ ದಿನ ಗುರುವಾರ ನಮಗೆ ಪುಷ್ಯ ಯೋಗ ಪ್ರಾಪ್ತವಾಗಿದೆ. ಈ ಗುರುಪುಷ್ಯ ಅಮೃತ ಯೋಗ ಅಂತ ಹೇಳಿ ಇದನ್ನು ನಾವು ಕರಿತೀವಿ. ಈ ಗುರುವಾರದಂದು ಪುಷ್ಯ ನಕ್ಷತ್ರ ಪ್ರಾಪ್ತವಾದಾಗ ಅದನ್ನು ನಾವು ಗುರುಪುಷ್ಯ ಅಮೃತ ಯೋಗ ಅಂತ ಹೇಳಿ ನಾವು ಅದನ್ನು ಕರಿತೀವಿ. ಪುಷ್ಯ ನಕ್ಷತ್ರ ಗುರುವಾರದಂದು ಬಿದ್ದಾಗ ಈ ರೂಪುಗೊಳ್ಳುವಂಥ ಮಂಗಳಕರ ಸಮಯ ಈ ಒಂದು ಗುರುಪುಷ್ಯ ಯೋಗ ಅಂತ ಹೇಳುವಂಥದ್ದು. ಯಾಕಂದರೆ ಬಹಳ ಶುಭ ಯೋಗ ಅಂತ ಹೇಳಿ ನಾವು ಇದನ್ನು ಕರಿತೀವಿ. ಸೊ ಯಾತಕ್ಕೆ ಈ ಒಂದು ದಿನವನ್ನು ಶುಭಯೋಗ ಅಂತ ಹೇಳ್ತೀವಿ ಅಂತ ಹೇಳಿದ್ರೆ, ನಮ್ಮ ಜ್ಯೋತಿಷದಲ್ಲಿ ಮಂಗಳಕರ ನಕ್ಷತ್ರ ಪುಂಜಗಳಲ್ಲಿ ಒಂದು ಅಂತ ಹೇಳಿ ಕರಿತೀವಿ ನಾವು ಇದನ್ನು ಪುಷ್ಯ ನಕ್ಷತ್ರವನ್ನು. ಸೊ ಈ ಪುಷ್ಯ ನಕ್ಷತ್ರದ ಮೂಲಕ ನಾವು ಗುರುಗ್ರಹ ಸಂಚರಿಸಿದಾಗ, ಈ ಪುಷ್ಯ ನಕ್ಷತ್ರದ ಮೂಲಕ ಗುರುಗ್ರಹವು ಸಂಚಾರ ಮಾಡಿದಾಗ ಈ ಗುರುಪುಷ್ಯ ಯೋಗ ಅನ್ನುವಂಥದ್ದು ಸೃಷ್ಟಿಯಾಗತ್ತೆ. ಈ ಗುರುಪುಷ್ಯ ನಕ್ಷತ್ರ ಕರ್ಕಾಟಕ ರಾಶಿಯ ಅಡಿಯಲ್ಲಿ ಬರುವಂಥದ್ದು ಅಂತ ಹೇಳಿ, ಮತ್ತು ಇದು ಗುರುವಿನೊಂದಿಗೆ ಸಂಬಂಧವನ್ನು ಹೊಂದಿರುವಂಥದ್ದು. ಹಾಗಾಗಿ ಈ ಗುರುಪುಷ್ಯ ಯೋಗದಿಂದ ವಿಶೇಷ ಅನುಗ್ರಹ ನಮಗೆ ಪ್ರಾಪ್ತವಾಗುತ್ತೆ. ಈ ದಿನ ನಾವು ಪಾರಾಯಣ ಮಾಡುವಂಥ ಶ್ಲೋಕ ಇರಬಹುದು, ಪೂಜೆ ಇರಬಹುದು, ಇದೆಲ್ಲವೂ ಕೂಡ ನಮಗೆ ವಿಶೇಷ ಫಲವನ್ನು ತಂದುಕೊಡುತ್ತೆ ಅನ್ನುವಂಥದ್ದು. ಇಂದಿನಿಂದ ಒಂದು ತಿಂಗಳು, ಅಂದರೆ ಈ ಪುಷ್ಯ ನಕ್ಷತ್ರದಿಂದ ಮುಂದಿನ ಪುಷ್ಯ ನಕ್ಷತ್ರದವರೆಗೂ ಕೂಡ ನಾವು ಒಂದು ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಕೊಂಡು ಒಂದು ಶ್ಲೋಕವನ್ನು ನಾವು ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಮಾಡಿದ್ದೆ ಆದರೆ ನಾವು ಕೇಳ್ಕೊಂಡಂತಹ ಕೆಲಸಗಳಿರಬಹುದು, ನಮ್ಮ ಸಂಕಲ್ಪ ಇರಬಹುದು, ಅದು ಖಂಡಿತವಾಗ್ಲೂ ಈಡೇರುತ್ತೆ ಅನ್ನುವಂಥದ್ದು ವೈಶಿಷ್ಟ್ಯ. ಈಗಾಗಲೇ ನಾನು ನಿಮ್ಗೆ ತಿಳಿಸ್ದೆ, ಪುಷ್ಯ ನಕ್ಷತ್ರ ಅಂದರೆ ಅದು ಗುರುಗ್ರಹದ ಒಂದು ಆಧಿಪತ್ಯದ ನಕ್ಷತ್ರ, ಗುರುಗ್ರಹಕ್ಕೆ ಸಂಬಂಧ ಇರುವಂಥ ಒಂದು ನಕ್ಷತ್ರ ಅಂಥೇಳಿ. ಹಾಗಾಗಿ ಈ ದಿನ ನಾವು ದತ್ತಾತ್ರೇಯರ ಒಂದು ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡ್ತಾ ಒಂದು ಸಂಕಲ್ಪದೊಂದಿಗೆ ಶ್ಲೋಕವನ್ನು ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇವೆ. ಬನ್ನಿ, ಸಂಕಲ್ಪವನ್ನು ನೀವು ಪ್ರತಿಯೊಬ್ಬರು ಕೇಳಿದ್ರಿ ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಹಾಕಿ ಅಂಥೇಳಿ. ಸಂಕಲ್ಪವನ್ನು ಕೂಡ ನಾನು ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಹಾಕಿರ್ತೀನಿ. ಈ ಶ್ಲೋಕವನ್ನು ಕೂಡ ನಾನು ನಿಮಗೆ 21 ಬಾರಿ ಪಾರಾಯಣವನ್ನು ಮಾಡಿ ಕೇಳಿಸ್ತೀನಿ. 21 ಬಾರಿ ಪ್ರತಿನಿತ್ಯವಾಗಿ ಈ ಶ್ಲೋಕವನ್ನು 21 ಬಾರಿ ನೀವು ಪಾರಾಯಣವನ್ನು ಮಾಡುವಂಥದ್ದು ಅಥವಾ ಕೇಳುವಂಥದ್ದು. ಈ ರೀತಿ ಮಾಡೋದ್ರಿಂದ ನಿಮ್ಮ ಇಷ್ಟಾರ್ಥಗಳು ನೆರವೇರುತ್ತೆ ಅನ್ನುವಂಥದ್ದು ಬಹಳಾನೇ ವೈಶಿಷ್ಟ್ಯ. ಸೊ ಸಂಕಲ್ಪ ಮಾತ್ರ ಇವತ್ತೊಂದು ದಿನ ಹೇಳ್ಕೊಂಡ್ರೆ ಸಾಕು, ಪ್ರತಿದಿನ ಹೇಳಬೇಕು ಅನ್ನೋದೇನಿಲ್ಲ. ಸಂಕಲ್ಪ ಇವತ್ತೊಂದು ದಿನ ಹೇಳ್ಕೊಳ್ಳಿ, ನಾಳೆಯಿಂದ ಜಸ್ಟ್ ಶ್ಲೋಕ ಹೇಳ್ಕೊಂಡ್ರೆ ಸಾಕು 21 ಸತಿ, ಸರಿನಾ? ಬನ್ನಿ, ಇವಾಗ ಶ್ಲೋಕ ಪಾರಾಯಣ ಶುರು ಮಾಡೋಣ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಅಸ್ಯ ಶ್ರೀ ದತ್ತಾತ್ರೇಯ ದ್ವಾದಶನಾಮಸ್ತೋತ್ರಮಂತ್ರಸ್ಯ ಪರಮಹಂಸ ಋಷಿಃ ಶ್ರೀ ದತ್ತಾತ್ರೇಯ ಪರಮಾತ್ಮಾ ದೇವತಾ ಅನುಷ್ಟುಪ್ ಛಂದಃ ಸಕಲ ಕಾಮನಾ ಸಿದ್ಧ್ಯರ್ಥೇ ಜಪೇ ವಿನಿಯೋಗಃ. ಪ್ರಥಮಸ್ತು ಮಹಾಯೋಗಿ ದ್ವಿತೀಯಃ ಪ್ರಭುರೀಶ್ವರಃ ತೃತೀಯಶ್ಚ ತ್ರಿಮೂರ್ತಿಶ್ಚ ಚತುರ್ಥೋ ಜ್ಞಾನಸಾಗರಃ ಪಂಚಮೋ ಜ್ಞಾನವಿಜ್ಞಾನಂ ಷಷ್ಠಃ ಸ್ಯಾತ್ ಸರ್ವಮಂಗಲಂ ಸಪ್ತಮೋ ಪುಂಡರೀಕಾಕ್ಷೋ ಅಷ್ಟಮೋ ದೇವವಲ್ಲಭಃ ನವಮೋ ನಂದದೇವೇಶೋ ದಶಮೋ ನಂದದಾಯಕಃ ಏಕಾದಶೋ ಮಹಾರುದ್ರಃ ದ್ವಾದಶೋ ಕರುಣಾಕರಃ ಏತಾನಿ ದ್ವಾದಶ ನಾಮಾನಿ ದತ್ತಾತ್ರೇಯ ಮಹಾತ್ಮನಃ ಮಂತ್ರರಾಜೇತಿ ವಿಖ್ಯಾತಂ ದತ್ತಾತ್ರೇಯ ಹರಃ ಪರಾಃ ಕ್ಷಯಾಪಸ್ಮಾರ ಕುಷ್ಠಾದಿ ತಾಪಜ್ವರ ನಿವಾರಣಂ ರಾಜದ್ವಾರೆ ಪಥೇ ಘೋರೆ ಸಂಗ್ರಾಮೇಷು ಜಲಾಂತರೆ ಗಿರೇ ಗೃಹಾಂತರೆ ರಣ್ಯೇ ವ್ಯಾಘ್ರಚೋರಭಯಾದಿಷು ಆವರ್ತನೆ ಸಹಸ್ರೇಷು ಲಭಂತೆ ವಾಂಛಿತಂ ಫಲಂ ತ್ರಿಕಾಲಂ ಯಃ ಪಠೇನ್ನಿತ್ಯಂ ಮೋಕ್ಷಸಿದ್ಧಿಮವಾಪ್ನುಯಾತ್ ದತ್ತಾತ್ರೇಯ ಸದಾ ರಕ್ಷೇತ್ ಯಶಃ ಸತ್ಯಂ ನ ಸಂಶಯಃ ವಿದ್ಯಾರ್ಥಿ ಲಭತೆ ವಿದ್ಯಾಂ ರೋಗಿ ರೋಗಾತ್ ಪ್ರಮುಚ್ಯತೆ ಅಪುತ್ರೋ ಲಭತೆ ಪುತ್ರಂ ದರಿದ್ರೇ ಲಭತೆ ಧನಂ ಅಭಾರ್ಯೋ ಲಭತೆ ಭಾರ್ಯಾಂ ಸುಖಾರ್ಥಿ ಲಭತೆ ಸುಖಂ ಮುಚ್ಯತೆ ಸರ್ವಪಾಪೇಭ್ಯೋ ಸರ್ವತ್ರ ವಿಜಯೀ ಭವೇತ್. ಪ್ರಥಮಸ್ತು ಮಹಾಯೋಗಿ. द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां, रोगी रोगात् प्रमुच्यते, अपुत्रो लभते पुत्रं, दरिद्रे लभते धनम्, अभार्यो लभते भार्यां, सुखार्थी लभते सुखं, मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां, रोगी रोगात् प्रमुच्यते, अपुत्रो लभते पुत्रं, दरिद्रे लभते धनम्, अभार्यो लभते भार्यां, सुखार्थी लभते सुखं, मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु। लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः। तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः। पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं। सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः। नवमो नन्ददेवेशो दशमो नन्ददायकः। एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादश नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं। राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे। गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु। आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः। तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः। पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं। सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः। नवमो नन्ददेवेशो दशमो नन्ददायकः। एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादश नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं। राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे। गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु। आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः। तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः। पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं। सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः। नवमो नन्ददेवेशो दशमो नन्ददायकः। एकादशो महारुद्रः। द्वादशो करुणाकरः। एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां, रोगी रोगात् प्रमुच्यते, अपुत्रो लभते पुत्रं, दरिद्रे लभते धनम्, अभार्यो लभते भार्यां, सुखार्थी लभते सुखं, मुच्यते सर्वपापेभ्यो, सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां, रोगी रोगात् प्रमुच्यते, अपुत्रो लभते पुत्रं, दरिद्रे लभते धनम्, अभार्यो लभते भार्यां, सुखार्थी लभते सुखं, मुच्यते सर्वपापेभ्यो, सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पञ्चमो ज्ञानविज्ञानं, षष्ठः स्यात् सर्वमङ्गलं, सप्तमो पुण्डरीकाक्षो, अष्टमो देववल्लभः, नवमो नन्ददेवेशो, दशमो नन्ददायकः, एकादशो महारुद्रः, द्वादशो करुणाकरः। एतानि 12 नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे, गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु, आवर्तने सहस्रेषु। लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः। तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः। पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं। सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः। नवमो नन्ददेवेशो दशमो नन्ददायकः। एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादश नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं। राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे। गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु। आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्। प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः। तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः। पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं। सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः। नवमो नन्ददेवेशो दशमो नन्ददायकः। एकादशो महारुद्रः द्वादशो करुणाकरः। एतानि द्वादश नामानि दत्तात्रेयमहात्मनः। मन्त्रराजेति विख्यातं दत्तात्रेयहरः पराः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणं। राजद्वारे पथे घोरे सङ्ग्रामेषु जलान्तरे। गिरे गृहान्तरे रण्ये व्याघ्रचोरभयादिषु। आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं। त्रिकालं यः पठेन्नित्यं मोक्षसिद्धिमवाप्नुयात्। दत्तात्रेय सदा रक्षेत् यशः सत्यं न संशयः। विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते। अपुत्रो लभते पुत्रं दरिद्रे लभते धनम्। अभार्यो लभते भार्यां सुखार्थी लभते सुखं। मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत्।